देवानां मानवानां करकमलवरी सेवन्याङ्ग्रसनां संसारपालयनीं कलिकलुषहरा दिव्यरूपा वरेण्याम् आवाहयं देवी कान्ताप्रलिप्यमातरा यस्यास्मरणमात्रेण सर्वपापप्रणाशनमो त्वं देवी त्वं जगद्माता त्वमेव शिवसुन्दरा गायत्री त्वं च सावित्री यमुना त्वं च सरस्वती नागपति कल्याणी शुभं भुजाग्रहाण वस्त्र सहितं स्वाहं देवीमावयामो पूर्वस्यो सत्यधेनवे नमः धेनविमावयमन्त्रायच्च यवचतिष्ठत्नाधिष्ठान गुरु आवासनस्थापनदेव्यामसनिरोधनकरीकरण अपगुण्डमदनमुद्रा परिमुद्रणानि पूर्वस्यो धेनव्यासनं नमः धेनवे पादासनं नमः धेनवे अर्घ्यं स्वाहा धेनवे गन्धो नमः धेनवे पुष्पाणि समर्पयामि गन्धो नमः सिन्दूरं समर्पयामि पुष्पमाल्यं गौषटम्। ततः अंगपूजा कुर्यात् गो शुङ्गमूलये ॐ ब्रह्म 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 विष्णुभ्यां नमः गन्धो नमः पुष्पाणि गौजल शृङ्गाग्रि सर्वतीर्थेभ्यो नमः श्रीमत् शिरोमध्ये महादेवाय नमः ललाटाग्रे गौजे नमः नासावञ्चं सर्वमुखाय नमः नासापुटे कमलाश्वेतराभ्यां नमः कर्णयो अश्विनी कुमाराभ्यां नमः नेत्रयो शशिभास्कराभ्यां नमः दन्तेषु सर्व वायवे नमः जिह्वायां वरुणाय नमः ओंकारं सरस्वत्यै नमः गण्डयोम मासपक्षेभ्यो नमः गोष्ठे ॐ सन्ध्यादयाय नमः ग्रीवायां इन्द्राय नमः गलकर्मकर्मति रक्षेभ्यो नमः ॐ उरसि सत्येभ्यो नमः गन्धयो धर्माय नमः पुरमध्ये गन्धर्वाभ्यो नमः पुराग्रे ॐ पद्मजेभ्यो नमः पुरपार्श्वे अप्सरेभ्यो नमः एकादशरुद्रेभ्यो नमः ॐ वसुभ्यो नमः पितृभ्यो नमः सोमाय नमः सरसादित्याय नमः सूर्यरश्मिने नमः ॐ गङ्गाय नमः ॐ जमुनाय नमः हिरं सरस्वत्यै नमः नर्मदाय नमः पाय नमः ॐ नर्मदाय नमः इति गन्धर्व पुष्पाणि कामये नमः धूपसंस्कारम् ॐ भूर्भुवस्सुः कामदेवी धूपं स्वाहा दीपं स्वाहा धूपदीपन्यात्मनियतमो स्वधा नैवेद्य संस्कार। ଯେତେ ଦେଇପାରିବା ଯାଉନ ଆସୁନ ଏଇଠି ବନ୍ଧା ହବ ତାକୁ ଯେତେ ଖାଇବାକୁ। ଆଜି ତମ ସମସ୍ତଙ୍କର ମାତା ତ ମା ସମସ୍ତଙ୍କର ଗାଈ ଆଗରେ ଦେଇଦେବ, ଗାଈ ଖାଇବାକୁ, ଗାଈ ଘାସ ଭାବି ଚୋବେଇ ଦେବ, ଗାଈ ଘାସ। ତାକୁ ବାଡ଼ିଲେ ଭଲ ଆରେ କାଙ୍ଗାଳ ଦେଲା ତମକୁ, ଆମର ପୂଜା ସହିତ ତମେ କାଙ୍ଗାଳ ଦେଲା, ମଉସା ନବ ଦେଲା, ମଉସା ଦେଲା, ମଉସା ମଉସା ନଉଛି ଯୋଉ ପଇସା 30 ଟଙ୍କା ହେଲା ଗୋଟାକୁ, ଯାଇ ଯାଇକି ଯାହା ଖର୍ଚ୍ଚ କରିଥା, 30 ଟଙ୍କା ଗୋଟାକୁ। ପାଞ୍ଚଟା ଦବ କହିବି ଆଡ଼େ ଗୋଟେ ଗୋଟେ ଦବ। ଚାଲିଛି ଚାଲିଛି। ଗୋପାନାୟ ସ୍ୱାହା। सुरविष्णुमाता नित्यविष्णुमदस्थिता ग्रासौ गृह्णान्तु मादेनो जान्ति भूर्वस्वः अपमो भुवताक्षरमयुज्यं स्वाहा परिजन्तात्मनियतं शोधा प्राणाय प्राणाय व्यनाय समानाय स्वाहा प्रत्यात्मनियतमो शोधा ततः दुष्टादुगाम पापो दुरास्तुगाम सुविद्रोहि तरञ्जितास्तु परनिमित्तं गोविन्दतुल्यो नमस्कुर्यन्ति तमसष्टमस्तमे ददाति विद्यां पापमहन्यत्र विदर्शनं च सैव चार्यं हरिभूजयेत गोविन्दतुल्यो नमस्ति किञ्चित्। ॐ तृणानि तत्सस्यानि वने चरित्राभित्वां त्वयमृतं भवन्ति। ॐ जगदोजातस्य पुनर्विलोकां सर्वलोकेभ्यो नमस्ति किञ्चित्। ॐ पदार्थं नमस्कृत्य प्रजाजगवद प्रदक्षिणामुः प्रदक्षिणीकृतानेक सप्तदीपवसुन्धरा मातर सर्वभूतानां गाव सर्वप्रद शुभ शुभप्रदा अबुधिमा अताक्षतनित्यं गावकार्या प्रदक्षिणा नमस्कार। ॐ नमो बुद्भ्यो श्रीमद्बुद्भ्यो सरस्वद्भ्यो एव च नमो ब्रह्मस्वतभ्यंस पवित्राभ्यो नमो नमः। पंचमाभुजत्वना मध्यमनिमोदतो आकाशं मध्ये ददातिरानन्दा तस्मै देवै नमो नमः। सर्वकामदुरे देवी सर्वतीर्थाधीशके पावनेश्वरविश्रेष्ठे देवी तुभ्य नमो नमः। जयावरो जगत्स्थापकं नमो साधेन शिरसा वन्दे भूतवद्य समातर त्वं सर्वदेवानां त्वं च जगद्यस्य त्वं तीर्थ सर्वतीर्थानां नमस्तेषु सदा तृणैर्कुलाख्येषु देवलेभ्यः क्रीडान्तो रामसूनस्वचा किरणसमदोभुक्तं सिद्धजापि वरिमुक्ता लालक्ष्मी सर्वभूतानां जातविष्णोपदेशिता धेनुरूपेण सा देवी मम पापो यमतो बोलंदे कवार राम मंगल हे बोलंदे कवार ईश्वर कल्याण हे बोलंदे कवार समस्त वर्तमान धर्ममाच्या पूर्ण हे बोलंदे कवार आहुरी कवार हरि बोल। ବନ୍ଦାପନା ଟିକେ କରନ୍ତୁ ମାତାଙ୍କୁ, ଯିଏ ଯାହା ଖାଇବାକୁ ଦେବା କଥା ଦିଅନ୍ତୁ।